श्रीगुरुभ्यो नमः। हरिः ॐ। शन्नो मित्रस्यं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ॐ शान्तिः शान्तिः शान्तिः। शिक्षां व्याख्यास्यामः वर्णस्वरः मात्राबलं सामसन्तानः युत्युक्तस्येक्षाध्यायः सहनौ यशः सहनौ ब्रह्मवर्चसम् अतातस्सगुंहिताया उपनिषदं व्याख्यास्यामः पञ्चस्वधिकरणेषु अधिलोकमधिज्योतिषमधिविद्यमधिप्रजमध्यात्मं तामहासगुंहिता इत्याचक्षते। अताधिलोकं पृथिवीपूर्वरूपं द्यौरुत्तररूपम् आकाशस्सन्धिः वायुस्सन्धानम् इत्यधिलोकम् अदाधिज्योतिषम् अग्निः पूर्वरूपम् आदित्य उत्तररूपम् आपस्सन्धिः वैद्युतस्सन्धानम् इत्यधिज्योतिषम् अदाधिविध्यम् आचार्यपूर्वरूपम् अन्तेवास्युत्तररूपं विद्यासन्धिः प्रवचनगुं सन्धानम् इत्यधिविध्यम् अदाधिप्रजं मातापूर्वरूपं पितोत्तररूपं प्रजासन्धिः प्रजननगुं सन्धानम् इत्यधिप्रजम् अधाध्यात्मम् अधराहनुपूर्वरूपम् उत्तराहनुरुत्तररूपं वाक्सन्धिः जिह्वासन्धानम् इत्यध्यात्मम् इति महासगुंहिताः। य एवमेतामहासगुंहिता व्याख्याता वेद सन्धीयते प्रजया पशुभिः ब्रह्मवर्चसेनान्नाद्येन सुवर्गेण लोकेन यश्चन्दसा मृषभो विश्वरूपः छन्दोभ्योऽध्यमृता सम्बभूव समेन्द्रो मेधया स्पृणोतु समेन्द्रो मेधया स्पृणोतु अमृतस्य देवधारणो भूयासं शरीरं मे विचर्षणं जिह्वा मे मधुमत्तमा करणाभ्यां भूरिविश्रुवं ब्रह्मणः कोशोऽसि मेधया पिहितः श्रुतं मे गोपायाम् आवहन्ति वितन्वानां कुर्वाणा चिरमात्मनः वासागुंसि मम गावश्च अन्नपाने च सर्वदा ततो मे श्रियमावह लोमसां पशुभिः सह स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा विमायन्तु ब्रह्मचारिणः स्वाहा प्रमायन्तु ब्रह्मचारिणः स्वाहा दमायन्तु ब्रह्मचारिणः स्वाहा शमायन्तु ब्रह्मचारिणः स्वाहा यशो जनेशानि स्वाहा श्रेयान्वस्य सोऽसानि स्वाहा तन्त्वा वह प्रविशानि स्वाहा समाभग प्रविश स्वाहा तस्मिन् सहस्रशाखे निभगाहं त्वयि मृजे स्वाहा यथा प्रभतायन्ति यदा मासा अहर्जरं
एवं मां ब्रह्मचारिणः धातरायन्तु सर्वतः स्वाहा प्रतिवेशोऽसि प्रमावाहि प्रमापद्यस्व भूर्भुवः सुवरिति वा एतास्तिस्रो व्याहृतयः तासामुहस्मैतां चतुर्धीं माहासमस्य प्रवेदयते मह इति तद्ब्रह्मा स आत्मा अङ्गान्यन्या देवताः भूरिति वा अयं लोकः भुव इत्यन्तरिक्षं सुवरित्यसौ लोकः मह इत्यादित्यः आदित्येन वाव सर्वे लोका महीयन्ते भूरिति वा अग्निः भुव इति वायुः सुवरित्यादित्यः मह इति चन्द्रमाः चन्द्रमसा वाव सर्वाणि ज्योतिगुंसि महीयन्ते भूरिति वा रुचः भुव इति सामानि सुवरिति यजोगुंसि मह इति ब्रह्मा ब्रह्मणा वाव सर्वे वेदा महीयन्ते भूरिति वै प्राणः भुव इत्यपानः सुवरिति व्यानः मह इत्यन्नम् अन्नेन वाव सर्वे प्राणा महीयन्ते तावा एताश्चतस्रश्चतुर्धा चतस्रश्चतस्रो व्याहृतयः तायो वेद स वेद ब्रह्मा सर्वेऽस्मै देवा बलिमावहन्ति स य एषोऽन्तरहृदय आकाशः तस्मिन्नयं पुरुषो मनोमयः अमृतो हिरण्मयः अन्तरेण तालुके य एषस्तन इवावलम्भते सेन्द्रयोनिः यत्रासौ केशान्तो विवर्तते व्यपोह्य शीर्षकपाले भूरित्यग्नौ प्रतितिष्ठति भुव इति वायौ सुवरित्यादित्ये मह इति ब्रह्मणि आप्नोति स्वराज्यम् आप्नोति मनसस्पतिं वाक्पतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरं ब्रह्मा सत्यात्मप्राणारामं मन आनन्दं शान्तिसमृद्धममृतम् इति प्राचीनयोग्योपास्व पृथिव्यन्तरिक्षं द्यौर्दिशो वान्तरदिशः अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आपवोषधयो वनस्पतय आकाश आत्मा इत्यधिभूतम् अदाध्यात्मं प्राणो व्यानोपानवुदानः समानः चक्षुश्रोत्रं मनो वाक्त्वकु चर्ममागुं सग्गुस्नावास्ति मज्जाम् एतदधिविदाय रुचिरवोचतु पाङ्क्तं वा इदगुं सर्वं पाङ्क्तेनैव पाङ्क्तग्गुस्पृणोतीति ओमिति ब्रह्मा ओमितेदगुं सर्वम् ओमित्येतदनुकृतिः स्म वा आप्यो श्रावयेत्याश्रावयन्ति ओमिति सामानि गायन्ति ओगुं सोमतिशस्त्राणि शगुं सन्ति ओमित्यद्वर्युप्रतिगरं प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मण प्रवक्षन्नाह ब्रह्मोपाप्नवानीति ब्रह्मैवोपाप्नोति ऋतं च स्वाध्याय प्रवचने च सत्यं च स्वाध्याय प्रवचने च तपश्च स्वाध्याय प्रवचने च दमश्च स्वाध्याय प्रवचने च शमश्च स्वाध्याय प्रवचने च अग्नयश्च स्वाध्याय प्रवचने च अग्निहोत्रं च स्वाध्याय प्रवचने च अतिदयश्च स्वाध्याय प्रवचने च
मानुषं च स्वाध्याय प्रवचने च प्रजा च स्वाध्याय प्रवचने च प्रजनश्च स्वाध्याय प्रवचने च प्रजातिश्च स्वाध्याय प्रवचने च सत्यमिति सत्यवचाराधीतरः तप इति तपो नित्यः पौरिशिष्टिः स्वाध्याय प्रवचने ये वेति नाको मौद्गल्यः तद्दितपस्तद्दितपः अहं वृक्षस्य रेरिव केत्यपृष्ठं गिरेरिव ऊर्ध्वपवित्रो वाजिनीवस्वमृतमस्मि द्रविणगुंसवच्छसं सुमेधा अमृतोऽक्षितः इति त्रिशङ्कोर्वेदानुवचनं वेदमनोच्याचार्योऽन्ते वासिनमनुशास्ति सत्यं वद धर्मं चर स्वाध्यायान्मा प्रमदः आचार्याय प्रयन्धनमाहृत्य प्रजातन्तुं मा व्यवस्यैः सत्यान्न प्रमदितव्यं धर्मान्न प्रमदितव्यं कुशलान्न प्रमदितव्यं भूत्यैन प्रमदितव्यं स्वाध्याय प्रवचनाभ्यान्न प्रमदितव्यं देवपितृकार्याभ्यान्न प्रमदितव्यं मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवद्यानि कर्माणि तानि सेवितव्यानि नो इतराणि यान्यस्माकं सुचरितानि तानि त्वयोपास्यानि नो इतराणि एके चारुमच्छ्रेया गुंसो ब्राह्मणाः तेषां त्वयासनेन प्रश्वसितव्यं श्रद्धया देयम् अश्रद्धया देयं श्रिया देयं ह्रिया देयं भिया देयं संविदा देयम् अदयति ते कर्म विचिकित्सा वा वृत्तविचिकित्सा वा स्यात् ये तत्र ब्राह्मणाः सम्मर्षिणः युक्ता आयुक्ताः अलुक्षा धर्मकामा स्युः यदा ते तत्र वर्तेरन् तदा तत्र वर्तेदाः अदाभ्याख्यातेषु ये तत्र ब्राह्मणाः सम्मर्षिणः युक्ता आयुक्ताः अलुक्षा धर्मकामा स्युः यदा ते तेषु वर्तेरन् तदा तेषु वर्तेदाः एष आदेशः एष उपदेशः एषा वेदोपनिषत् एतदनुशासनम् एवमुपासितव्यम् एवमुचैतदुपास्यं शन्नो मित्रस्यं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशं ऋतमवादिशं सत्यमवादिशं तन्मामावेतुं तद्वक्तारमावेतुम् आवीन्माम् आवीद्वक्तारम् ॐ शान्तिः शान्तिः शान्तिः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। ब्रह्मविदा आप्नोति परं तदेशाभ्युक्ता सत्यं ज्ञानमनन्तं ब्रह्म यो वेदनिहितं गुहायां परमे व्योमन् सोऽश्नुते सर्वान् कामान् सह ब्रह्मणा विपश्चितेति तस्माद्वा एतस्मादात्मन आकाशः सम्भूतः आकाशाद्वायुः वायोरग्निः अग्नेरापः अद्भ्यः पृथिवी
पृथिव्या ओषधयः ओषधीभ्योऽन्नम् अन्नात् पुरुषः स वा एष पुरुषोऽन्नरसमयः तस्येदमेव शिरः अयं दक्षिणपक्षः अयमुत्तरपक्षः अयमात्मा इदं पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति अन्नाद्वै प्रजा प्रजायन्ते याः काश्च पृथिवीगुःसृताः अदो अन्नेनैव जीवन्ति अदैनदपि यन्त्यन्तः अन्नगुं हि भूतानां ज्येष्ठं तस्मात् सर्वौषधमुच्यते सर्वं वैतेन्नमाप्नुवन्ति येन्नं ब्रह्मोपासते अन्नगुं हि भूतानां ज्येष्ठं तस्मात् सर्वौषधमुच्यते अन्नात् भूतानि जायन्ते जातान्यन्नेन वर्धन्ते अध्यतेत्ति च भूतानि तस्मादन्नं तदुच्यत इति तस्माद्वा एतस्मादन्नरसमयात् अन्योऽन्तर आत्मा प्राणमयः तेनैष पूर्णः स वा एष पुरुषविद एव तस्य पुरुषविधताम् अन्वयं पुरुषविदः तस्य प्राण एव शिरः व्यानो दक्षिणपक्षः अपान उत्तरपक्षः आकाश आत्मा पृथिवी पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति प्राणं देवा अनुप्राणन्ति मनुष्या पशवश्च ये प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यते सर्वमेव त आयुर्यन्ति ये प्राणं ब्रह्मोपासते प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यत इति तस्यैष एव शारीर आत्मा यः पूर्वस्यां तस्माद्वा एतस्मात् प्राणमयात् अन्योऽन्तर आत्मा मनोमयः तेनैष पूर्णः स वा एष पुरुषविद एव तस्य पुरुषविधताम् अन्वयं पुरुषविदः तस्य यजुरेव शिरः रुद्दक्षिणपक्षः सामोत्तरपक्षः आदेश आत्मा अदर्वाङ्गिरसपुच्छं प्रतिष्ठा तदप्येष श्लोको भवति यतो वाचो निवर्तन्ते अप्राप्य मनसा सह आनन्दं ब्रह्मणो विद्वान् न बिभेति कदाचनेति तस्यैष एव शारीर आत्मा यः पूर्वस्यां तस्माद्वा एतस्मान्मनोमयात् अन्योऽन्तर आत्मा विज्ञानमयः तेनैष पूर्णः स वा एष पुरुषविद एव तस्य पुरुषविधताम् अन्वयं पुरुषविदः तस्य श्रद्धैव शिरः ऋतं दक्षिणपक्षः सत्यमुत्तरपक्षः योग आत्मा महपुच्छं प्रतिष्ठा तदप्येष श्लोको भवति विज्ञानं यज्ञं तनुते कर्मानुतनुतेऽपि च विज्ञानं देवाः सर्वे ब्रह्मज्येष्ठमुपासते विज्ञानं ब्रह्म चेद्वेदां तस्माच्चेन्न प्रमाद्यति शरीरे पाप्मनो हित्वा सर्वान् कामान् समश्नुत इति तस्यैष एव शारीर आत्मा यः पूर्वस्यां तस्माद्वा एतस्माद्विज्ञानमयात् अन्योऽन्तर आत्मानन्दमयः तेनैष पूर्णः स वा एष पुरुषविद एव तस्य पुरुषविधताम् अन्वयं पुरुषविदः
तस्य प्रियमेव शिरः मोदो दक्षिणपक्षः प्रमोद उत्तरपक्षः आनन्द आत्मा ब्रह्मपुच्छं प्रतिष्ठा तदप्येष श्लोको भवति असन्नेव स भवति असद्ब्रह्मेति वेद चेत् अस्ति ब्रह्मेति चेद्वेदां सन्तमेनन्ततो विदुरिति तस्यैष एव शारीर आत्मा यः पूर्वस्याम् अदातोऽनुप्रश्नाः उता विद्यानमुल्लोकं प्रेत्यां कश्चन गच्छति आहो विद्यानमुल्लोकं प्रेत्यां कश्चित् समश्नुता शोकामयतां बहुस्यां प्रजायेति सतपोतप्यतां सतपस्तप्त्वा यदगुं सर्वमसृजतां यदिदं किञ्चां तत्सृष्ट्वा तदेवानुप्राविशतु तदनुप्रविश्यां सच्चत्यच्चा भवतु निरुक्तं च निलयनं च विज्ञानं च सत्यं च नुतं च सत्यमभवतु यदिदं किञ्चां तत्सत्यमित्याचक्षते तदप्येष श्लोको भवति असद्वा इदमग्र आसीत् ततो वै सदजायतां तदात्मानग्स्वयमकुरुतां तस्मात् तस्सुकृतमुच्यत इति यद्वै तस्सुकृतं रसो वै सः रसगह्येवायं लब्ध्वानन्दी भवति को ह्योवान्यात् कप्राण्यात् यदेष आकाश आनन्दो न स्यात् एष ह्येवानन्दयाति यदा ह्येवैष एतस्मिन्नदृशेनात्म्ये निरुङ्क्ते निलयने भयं प्रतिष्ठां विन्दते अदसो भयं गतो भवति यदा ह्येवैष एतस्मिन्नुदरमन्तरं कुरुते अद तस्य भयं भवति तत्त्वेव भयं विदुषो मन्वानस्य तदप्येष श्लोको भवति भीषास्माद्वातपवते भीषोदेति सूर्यः भीषास्मादग्निश्चेन्द्रश्च मृत्युर्दावति पञ्चम इति सैषानन्दस्य मीमांसा भवति युवास्याः साधु युवाध्यायकः आशिष्टो दृढिष्ठो बलिष्ठः तस्येयं पृथिवी सर्वा वित्तस्य पूर्णा स्यात् स एको मानुष आनन्दः ते ये शतं मानुष आनन्दाः स एको मनुष्यगन्धर्वाणामानन्दः श्रोत्रियस्य च कामः तस्यां ते ये शतं मनुष्यगन्धर्वाणामानन्दाः स एको देवगन्धर्वाणामानन्दः श्रोत्रियस्य च कामः तस्यां ते ये शतं देवगन्धर्वाणामानन्दाः स एकपितॄणां शिरलोकलोकानामानन्दः श्रोत्रियस्य च कामः तस्यां ते ये शतं पितॄणां शिरलोकलोकानामानन्दाः स एक आजानजानान् देवानामानन्दः श्रोत्रियस्य च कामः तस्यां ते ये शतमजानजानान् देवानामानन्दाः स एकः कर्मदेवानां देवानामानन्दः ये कर्मणा देवानपि यन्ति श्रोत्रियस्य च कामः तस्यां ते ये शतं कर्मदेवानां देवानामानन्दाः स एको देवानामानन्दः श्रोत्रियस्य च कामः तस्यां ते ये शतं देवानामानन्दाः स एक इन्द्रस्यानन्दः श्रोत्रियस्य च कामः तस्यां ते ये शतमिन्द्रस्यानन्दाः स एको बृहस्पतेरानन्दः
श्रोत्रियस्य च कामः तस्यां ते ये शतं बृहस्पतेरानन्दः स एक प्रजापतेरानन्दः श्रोत्रियस्य च कामः तस्यां ते ये शतं प्रजापतेरानन्दः स एको ब्रह्मण आनन्दः श्रोत्रियस्य च कामः तस्यां स यश्चायं पुरुषे यश्च सावादित्ये स एकः स य एवं वितो अस्माल्लोकात् प्रेत्यां एतमन्नमयमात्मानमुपसङ्क्रामति एतं प्राणमयमात्मानमुपसङ्क्रामति एतं मनोमयमात्मानमुपसङ्क्रामति एतं विज्ञानमयमात्मानमुपसङ्क्रामति एतमानन्दमयमात्मानमुपसङ्क्रामति तदप्येष श्लोको भवति यतो वाचो निवर्तन्ते अप्राप्य मनसा सह आनन्दं ब्रह्मणो विद्वान् न बिभेति कुतश्च नेति एतगुं भवावनतपति किमहगुं साधुना करवं किमहं पापमकरवमिति स य एव विद्यानेते आत्मानग्गुस्पृणुते उभेह्येवैष एते आत्मानग्गुस्पृणुते य एवं वेद युत्युपनिषत् ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 भृगुर्वैवारुणिः वरुणं पितरमुपससार अदेहि भगवो ब्रह्मेति तस्मायेतत्प्रोवाच अन्नं प्राणं चक्षुश्रोत्रं मनोवाचमिति तगुंहोवाच यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत्प्रयन्त्यभिसंविशन्ति तद्विजिज्ञासस्व तद्ब्रह्मेति सतपोतप्यतां सतपस्तप्त्वा अन्नं ब्रह्मेति व्यजानातु अन्नाद्येव खल्विमानि भूतानि जायन्ते अन्नेन जातानि जीवन्ति अन्नं प्रयन्त्यभिसंविशन्तीति तद्विज्ञाय पुनरेव वरुणं पितरमुपससार अदेहि भगवो ब्रह्मेति तगुंहोवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति सतपोतप्यतां सतपस्तप्त्वा प्राणो ब्रह्मेति व्यजानातु प्राणाद्येव खल्विमानि भूतानि जायन्ते प्राणेन जातानि जीवन्ति प्राणं प्रयन्त्यभिसंविशन्तीति तद्विज्ञाय पुनरेव वरुणं पितरमुपससार अदेहि भगवो ब्रह्मेति तगुंहोवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति सतपोतप्यतां सतपस्तप्त्वा मनो ब्रह्मेति व्यजानातु मनसो ह्येव खल्विमानि भूतानि जायन्ते मनसा जातानि जीवन्ति मनःप्रयन्त्यभिसंविशन्तीति तद्विज्ञाय पुनरेव वरुणं पितरमुपससार अदेहि भगवो ब्रह्मेति तगुंहोवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति सतपोतप्यतां सतपस्तप्त्वा विज्ञानं ब्रह्मेति व्यजानातु विज्ञानाद्येव खल्विमानि भूतानि जायन्ते विज्ञानेन जातानि जीवन्ति विज्ञानं प्रयन्त्यभिसंविशन्तीति
तद्विज्ञायां पुनरेव वरुणं पितरमुपससार अधीहि भगवो ब्रह्मेति तगुंहोवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति स तपोतप्यता स तपस्तप्त्वा आनन्दो ब्रह्मेति व्यजानातु आनन्दाद्येव कल्विमानि भूतानि जायन्ते आनन्देन जातानि जीवन्ति आनन्दं प्रयन्त्वपि संविशन्तीति सैषा भार्गवी वारुणी विद्यां परमे व्योमन् प्रतिष्ठिता स य एवं वेद प्रतितिष्ठति अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्याम् अन्नन्न निन्द्यात् तद्व्रतं प्राणो वा अन्नं शरीरमन्नादं प्राणे शरीरं प्रतिष्ठितं शरीरे प्राणप्रतिष्ठितः तदेतदन्नमन्ये प्रतिष्ठितं स य एतदन्नमन्ये प्रतिष्ठितं वेद प्रतितिष्ठति अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्याम् अन्नन्न परिचक्षितां तद्व्रतम् आपो वा अन्नं ज्योतिरन्नादम् अप्सु ज्योतिप्रतिष्ठितं ज्योतिष्यापप्रतिष्ठिताः तदेतदन्नमन्ये प्रतिष्ठितं स य एतदन्नमन्ये प्रतिष्ठितं वेद प्रतितिष्ठति अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्याम् अन्नं बहुकुर्वीतां तद्व्रतं पृथिवी वा अन्नम् आकाशोऽन्नादः पृथिव्यामाकाशप्रतिष्ठितः आकाशे पृथिवी प्रतिष्ठिता तदेतदन्नमन्ये प्रतिष्ठितं स य एतदन्नमन्ये प्रतिष्ठितं वेद प्रतितिष्ठति अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्यां न कञ्चन वसतौ प्रत्याचक्षीतां न कञ्चन वसतौ प्रत्याचक्षीतां तद्व्रतं तस्माद्यया कया च विदया बह्वन्नं प्राप्नुयात् आराध्यस्मा अन्नमित्याचक्षते एतद्वै मुखतोऽन्नगुं मुखतोऽस्मा अन्नगुं राध्यते एतद्वै मध्यतोऽन्नगुं मध्यतोऽस्मा अन्नगुं राध्यते एतद्वा अन्ततोऽन्नगुं अन्ततोऽस्मा अन्नगुं राध्यते य एवं वेद क्षेम इति वाची योगक्षेम इति प्राणापानयोः कर्मेति हस्तयोः गतिरिति पादयोः विमुक्तिरिति पायौ इति मानुषे समाज्ञाः अददैवीः तृप्तिरिति वृष्टौ बलमिति विद्युति यश इति पशुषु ज्योतिरिषु नक्षत्रेषु प्रजातिरमृतमानन्दयुत्युपस्ते सर्वमित्याकाशे तत्प्रतिष्ठेत्युपासीतां प्रतिष्ठावान् भवति तन्महयुत्युपासीतां महान् भवति तन्मनयुत्युपासीतां मानवान् भवति तन्नमयुत्युपासीतां नम्यन्ते स्मै कामाः तद्ब्रह्मेत्युपासीतां ब्रह्मवान् भवति तद्ब्रह्मण परिमरयुत्युपासीतां पर्येणं म्रियन्ते द्विषन्तः सपत्नाः पर्ये प्रिया आभ्रातृव्याः स यच्चायं पुरुषे यश्च सावादित्ये स एकः स
च य एवं वितुम् अस्माल्लोकात् प्रेत्याम् एतमन्नमयमात्मानमुपसङ्क्रम्याम् एतं प्राणमयमात्मानमुपसङ्क्रम्याम् एतं मनोमयमात्मानमुपसङ्क्रम्याम् एतं विज्ञानमयमात्मानमुपसङ्क्रम्याम् एतमानन्दमयमात्मानमुपसङ्क्रम्याम् इमान् लोकान् कामान्निकामरूप्यनुसञ्चरन् एतः सामगायन्नास्ते हा वुहा वुहा वो अहमन्नमहमन्नमहमन्नम् अहमन्नादोऽहमन्नादोऽहमन्नादः अहग्गुश्लोककृद्दहग्गुश्लोककृद्दहग्गुश्लोककृतु अहमस्मि प्रथमजारुतास्य पूर्वं देवेभ्यो अमृतस्य नाभयि यो मा ददाति स हि देवमावः अहमन्नमन्नमदन्तमाध्वीम् अहं विश्वं भुवनमभ्यभवाम् सुवर्णज्योतिः य एवं वेद युत्युपनिषत् ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः शान्तिः शान्तिः।